हरिः ओम्। संस्कृतानुरागिणः सहृदयाः भारतीयवैदिकपरम्परायाः संरक्षणार्थं संवर्धनार्थं अनुवर्तनार्थं च अत्र मया कश्चन चिक्रोडप्रयासः क्रियमाणः वर्तते। जनेषु विद्यमानस्य विज्ञानस्य अर्थात् विशिष्टज्ञानस्य प्रकाशनार्थं प्रदीपनार्थं वा प्रश्नाः सन्ति। अत्र एतस्य विप्रप्रश्नाः इति संक्षिप्तनाम दत्तं मया। अत्र 20 प्रश्नाः सन्ति। प्रत्येकं प्रश्नस्य उत्तरं चिन्तयितुं 20 क्षणात्मकः 20 सेकेण्ड्स् कालः वर्तते। साहाय्यार्थं अ इ उ ऋ इति 4 विकल्पाः अपि भवन्ति। यदा प्रश्नाः आगच्छन्ति तदा विकल्पाः अपि आगच्छन्ति। भवन्तः समीचीनं विकल्पं चित्वा एकस्मिन् पत्रे पुस्तके वा लिखन्तु। अनन्तरम् उत्तरमपि परिशीलयन्तु। अन्ते युष्माभिः कति साधूत्तराणि दत्तानि इति प्रतिस्पन्दमञ्जूषायां कमेण्ट् बाक्स् अवश्यं लिखन्तु। कुतो विलम्बः? शुभमस्तु। प्रप्रथमः प्रश्नः। महाभारतस्य लेखकः कः? महाभारतस्य लेखकः कः? युष्माकं समयः आरब्धः भवति। अत्र 4 विकल्पाः सन्ति। विकल्पः अ गणेशः, इ वाल्मीकिः, उ वेदव्यासः, ऋ नारदः। महाभारतस्य लेखकः कः? समयः अतीतः अस्ति। पश्यामः साधु उत्तरं किम् अस्ति इति। साधु उत्तरमस्ति अ गणेशः इति। महाभारतस्य लेखकः नाम लेखनकर्ता भवति गणेशः। महाभारतस्य निर्माता भवति वेदव्यासः। संस्कृते लेखकः नाम लिपिकर्ता इत्येव अर्थः, न तु रचयिता। अस्तु, द्वितीयं प्रश्नं पश्यामः। सिद्धाः भवन्तु। अत्र वर्तते द्वितीयः प्रश्नः। लक्ष्मणस्य पत्नी का? लक्ष्मणस्य पत्नी का? युष्माकं समयः आरब्धः अस्ति। अत्र 4 विकल्पाः सन्ति। अ श्रुतकीर्तिः, इ माण्डवी, उ उर्मिला, ऋ उर्वशी। लक्ष्मणस्य पत्नी का? चिन्तयन्तु। साधु उत्तरं लिखित्वा सिद्धाः भवन्तु। समयः अतीतः अस्ति। पश्यामः किं भवति साधु उत्तरम् इति। उ उर्मिला इति साधु उत्तरं। लक्ष्मणस्य पत्नी भवति उर्मिला इति। अस्तु, अग्रिमं प्रश्नं पश्यामः। सिद्धाः भवन्तु। तृतीयः प्रश्नः। सीतायाः अपरं नाम नास्ति। समयः आरब्धः भवति। एतेषु 4 विकल्पेषु सीतायाः अपरं नाम नास्ति। अ जानकी, इ मैथिली, उ वैदेही, ऋ धरित्री। किमस्ति साधु उत्तरं? सीतायाः अपरं नाम नास्ति। समयः अतीतः अस्ति। पश्यामः किं भवति साधु उत्तरम्। एतेषु सीतायाः नाम न भवति ऋ धरित्री इति। जनकस्य पुत्री आसीत् अतः जानकी। मिथिलायां सा जाता अतः मैथिली इति। विदेहराज्ये तस्याः जननम् अभवत् अतः वैदेही इति नामानि सन्ति। सीतायाः धरित्री इति भूम्याः नाम अस्ति। अतः ऋ इति साधु उत्तरम्। अग्रे पश्यामः चतुर्थं प्रश्नं। भवन्तः सिद्धाः भवन्तु। चतुर्थः प्रश्नः। धृतराष्ट्रस्य एकमात्रपुत्री का?
धृतराष्ट्रस्य एकमात्रपुत्री का समयः आरब्धः अस्ति अत्र चत्वारः विकल्पाः सन्ति अ शान्ता इ शीला उ दुश्शला ऋ गान्धारी समीचीनम् उत्तरं लिखित्वा सिद्धाः भवन्तु धृतराष्ट्रस्य एकमात्रपुत्री का अस्तु समयः 20 क्षणात्मकः कालः अतीतः अस्ति पश्यामः साधु उत्तरं किम् अस्ति इति दुश्शला उ दुश्शला इति साधु उत्तरं धृतराष्ट्रस्य एकमात्रपुत्री आसीत् सा अस्तु पञ्चमं प्रश्नं पृच्छामः इदानीं पञ्चमः प्रश्नः दृश्यते अत्र भगवद्गीतायां कति अध्यायाः सन्ति बहु सुलभः प्रश्नः अस्ति युष्माकं समयः आरब्धः सिद्धाः भवन्तु अत्र चत्वारः विकल्पाः दृश्यन्ते अ 100 इ 10 उ 16 ऋ 18 भगवद्गीतायां कति अध्यायाः सन्ति किमस्ति साधु उत्तरं शीघ्रं लिखित्वा सिद्धाः भवन्तु ओ समयः अतीतः अस्ति पश्यामः किमस्ति साधु उत्तरमिति विकल्पः ऋ 18 इति साधु उत्तरं भगवद्गीतायां 18 अध्यायाः सन्ति अस्तु षष्ठं प्रश्नं पृच्छामि सिद्धाः भवन्तु अत्र अस्ति षष्ठः प्रश्नः मत्तूरु इति संस्कृतग्रामः कस्मिन् राज्ये अस्ति प्रश्नः अत्र अस्ति मत्तूरु इति संस्कृतग्रामः कस्मिन् राज्ये अस्ति युष्माकं समयः आरब्धः अस्ति 20 क्षणात्मकः कालः अ आन्ध्रप्रदेशे इ केरले उ तमिळ्नाडु ऋ कर्णाटके किमस्ति साधु उत्तरम् आन्ध्रप्रदेशे वा केरले वा तमिळ्नाडुराज्ये वा कर्णाटकराज्ये वा मत्तूरु इति संस्कृतग्रामः कस्मिन् राज्ये अस्ति समयः अतीतः अस्ति भवन्तः लिखितवन्तः इति भावयामि अस्तु पश्यामः किमस्ति साधु उत्तरम् अस्ति ऋ कर्णाटके मत्तूरु इति संस्कृतग्रामः कर्णाटकराज्ये शिवमोग्गामण्डले अस्ति अस्तु अग्रिमप्रश्नं पृच्छामि सिद्धाः भवन्तु अत्र दृश्यते अग्रिमः प्रश्नः सप्तमः प्रश्नः शकुन्तला कस्य महर्षेः आश्रमे आसीत् शकुन्तला कस्य महर्षेः आश्रमे आसीत् इति प्रश्नः समयः आरब्धः अत्र चत्वारः विकल्पाः सन्ति अ वसिष्ठस्य इ कण्वस्य उ विश्वामित्रस्य ऋ गौतमस्य शकुन्तला कस्य महर्षेः आश्रमे आसीत् उत्तरं लिखित्वा सिद्धाः भवन्तु सर्वे सिद्धाः इति भावयामि उत्तरं पश्यामः किमस्ति साधु उत्तरमिति इ कण्वस्य आश्रमे शकुन्तला आसीत् साधु उत्तरं प्रायः भवन्तः सर्वे अलिखन् इति भावयामि अग्रिमं प्रश्नं पश्यामः किमस्ति इति सर्वे सिद्धाः भवन्तु अष्टमं प्रश्नम् अहं पृच्छामि इदानीं प्रश्नः अत्र अस्ति आञ्जनेयस्य जनकः कः आञ्जनेयस्य जनकः कः इति प्रश्नः समयः आरब्धः अस्ति अत्र चत्वारः विकल्पाः अपि आगताः अ वाली इ वायुदेवः उ केसरी ऋ सुग्रीवः किमस्ति अत्र साधु उत्तरम् आञ्जनेयस्य जनकः कः ओ युष्माकं समयः अभवत् पश्यामः किमस्ति साधु उत्तरमस्ति इति उ केसरी इति साधु उत्तरम् वायुदेवस्य पुत्रः आञ्जनेयः इति वयं वदामः वायुदेवस्य अनुग्रहात् जातः किन्तु आञ्जनेयस्य पिता अस्ति केसरी इति वानरराजः अस्तु इदानीम् अग्रिमप्रश्नं पश्यामः सर्वेपि अत्र भवति अग्रिमः नवमः प्रश्नः सिद्धाः भवन्तु अर्जुनस्य शङ्खस्य नाम किम् प्रश्नः अर्जुनस्य शङ्खस्य नाम किम् समयः आरब्धः 20 क्षणात्मकः कालः अत्र चत्वारः विकल्पाः सन्ति अ पाञ्चजन्यः इ देवदत्तः उ अनन्तविजयः ऋ पौण्ड्रः किमस्ति अत्र साधु उत्तरम् अर्जुनस्य शङ्खस्य नाम किम् उत्तरं लिखन्तु सिद्धाः भवन्तु
अस्तु, समयः अतीतः अस्ति। किमस्ति एतस्य साधु उत्तरम् इति पश्यामः। ई विकल्पः देवदत्तः इति अर्जुनस्य शङ्खस्य नाम भवति। भगवद्गीतायां श्लोकेषु अयं विचारः अस्ति। अस्तु, अग्रिमं प्रश्नं पृच्छामि अहम् इदानीं। सर्वे सिद्धाः भवन्तु। दशमः प्रश्नः अस्ति। दृश्यफलके इदानीं दृश्यते एव, पश्यन्तु। महाभारतयुद्धं कति दिनानि आसीत्? महाभारतयुद्धं कति दिनानि आसीत् इति पश्यामः। अत्र चत्वारः विकल्पाः के सन्ति इति। अ 100, इ 10, उ 18, ऋ 50। साधु उत्तरं चिन्तयन्तु। महाभारतयुद्धं कति दिनात्मककालं स्वीकृतमस्ति इति भवद्भिः वक्तव्यम्। अस्तु, उत्तरं लिखितवन्तः। पश्यामः साधूत्तरं किमस्ति इति। उ 18 इति महाभारतयुद्धस्य कालः भवति। 18 दिनानि महाभारतयुद्धं प्राचलत्। अस्तु, अभिनन्दनानि ये साधूत्तरं लिखितवन्तः। इदानीम् अग्रिमं प्रश्नं पृच्छामि। उत्तरं लेखितुं सिद्धाः भवन्तु। 11 प्रश्नः। एषा दशरथस्य पत्नी नास्ति। एषा दशरथस्य पत्नी नास्ति। समयः आरब्धः अस्ति। 4 विकल्पाः सन्ति। साधु उत्तरं चिनुत। अ सुभद्रा, इ सुमित्रा, उ कौसल्या, ऋ कैकेयी। एतेषु विकल्पेषु कः विकल्पः साधु उत्तरं भवति इति चिन्वन्तु। दशरथस्य पत्नी नास्ति इति। ओहो, समयः अतीतः अस्ति। पश्यामः किं भवति साधु उत्तरमस्ति इति। असुभद्रा इति साधु उत्तरं। सुभद्रा दशरथस्य पत्नी न आसीत्। सुमित्रा, कौसल्या, कैकेयी एताः तिस्रः दशरथस्य पत्न्यः, भार्याः आसन्। अस्तु, अग्रिमं प्रश्नं पश्यामः किमस्ति इति। 12 प्रश्नः अस्ति। एषः आयुर्वेदशास्त्रज्ञः न आसीत्। एषः आयुर्वेदशास्त्रज्ञः न आसीत्। समयः आरब्धः अस्ति। अ चरकः, इ आर्यभट्टः, उ वाग्भटः, ऋ सुश्रुतः। एषः आयुर्वेदशास्त्रज्ञः न आसीत्। साधु उत्तरं चिन्वन्तु। समयः अतीतः। 20 क्षणात्मकः कालः। पश्यामः किं भवति साधु उत्तरम् अत्र इति। इ आर्यभट्टः एषः गणितज्ञः आसीत्, विज्ञानी मेधावी आसीत्। सः आयुर्वेदशास्त्रज्ञः न आसीत्। चरकः, वाग्भटः, सुश्रुतः एते त्रयः प्रसिद्धाः आयुर्वेदविज्ञानिनः आसन्। मन्ये सर्वेपि साधु उत्तरं लिखितवन्तः इति। अग्रे गच्छामः। 13 प्रश्नः भवति। पश्यन्तु सम्यक्। उत्तरार्थं सिद्धाः भवन्तु। प्रश्नः अत्र अस्ति। नाट्यशास्त्रम् इति ग्रन्थस्य रचयिता कः? नाट्यशास्त्रम् इति ग्रन्थः अस्ति, तस्य निर्माता कः इति प्रश्नः। समयः आरब्धः। 20 क्षणात्मकः कालः, 20 सेकेण्ड्स्। अ पाणिनिः, इ भरतमुनिः, उ वेदव्यासः, ऋ चाणक्यः। नाट्यशास्त्रं ग्रन्थस्य रचयिता कः? शीघ्रम् उत्तरं चिन्वन्तु। सिद्धाः भवन्तु। समयः अतीतः अस्ति इति सूचयति अत्र। पश्यामः किं भवति साधु उत्तरम् एतेषु 4 विकल्पेषु। इ भरतमुनिः नाट्यशास्त्रस्य रचयिता, अतः भरतनाट्यम् इत्यपि वयं जानीमः नाम। भरतमुनिः नाट्यशास्त्रस्य रचयिता अस्ति। अभिनन्दनानि ये साधु उत्तरम् अलिखन्। अग्रे गच्छामः। 14 प्रश्नः अस्ति अत्र आगच्छति। अस्तु, आगतः अस्ति प्रश्नः। जाह्नवी इति प्रसिद्धा का? जाह्नवी इति का प्रसिद्धा? समयः आरब्धः। केवलं 20 क्षणात्मकः कालः। अ जानकी, इ सरस्वती, उ भागीरथी, ऋ पार्वती। कः विकल्पः साधु भवति? जाह्नवी इति प्रसिद्धा का? शीघ्रं चिन्तयन्तु।
उत्तरं लिखित्वा सिद्धाः भवन्तु। समयः अतीतः अस्ति। पश्यामः एतेषु चतुर्षु विकल्पेषु साधु उत्तरं किं भवति इति। उ भागीरथी इति विकल्पः साधु उत्तररूपेण अत्र दृश्यते। जाह्नवी इति गङ्गानद्याः नाम अस्ति। जन्नोः तनया जह्नुः इति महर्षिः गङ्गां सः पीतवान्, अनन्तरं सः कर्णद्वारा त्यक्तवान्, अतः तस्याः नाम जाह्नवी इति आगतम्। अस्तु, पश्यामः अग्रिमं प्रश्नम्। अत्र दृश्यते इदानीम् अग्रिमः प्रश्नः। सर्वे सिद्धाः भवन्तु। 15 प्रश्नः। अयं नन्दिवाहनः कः? नन्दिवाहनः कः? युष्माकं समयः आरब्धः अस्ति। 4 विकल्पाः अपि आगताः। अ शिवः, इ सुब्रह्मण्यः, उ इन्द्रः, ऋ गोपालः। नन्दिवाहनः कः? सर्वे प्रायः जानन्ति। बहु सुलभः प्रश्नः अस्ति। उत्तरं सिद्धमिति भावयामि। समयः अपि अतीतः। 20 क्षणात्मकः कालः। पश्यामः किमस्ति साधु उत्तरम् अत्र इति। नन्दिवाहनः भवति शिवः। अ शिवः इति ये उत्तरं लिखितवन्तः तेषाम् उत्तरं साधु भवति। 1 अङ्कः भवति। अग्रिमः प्रश्नः भवति। पश्यामः अत्र किमस्ति इति। 16 प्रश्नः। मेघदूतम् इति ग्रन्थस्य निर्माता कः? अत्र विकल्पेषु साधु उत्तरं चिन्वन्तु। अ भासः, इ कालिदासः, उ बाणभट्टः, ऋ व्यासः। मेघदूतम् इति ग्रन्थस्य निर्माता अथवा रचयिता कः? एतेषु 4 विकल्पेषु कः अस्ति? शीघ्रं चिन्वन्तु। सिद्धाः भवन्तु। ओ समयः अतीतः अस्ति। पश्यामः किं भवति साधु उत्तरम् इति। इ कालिदासः। मेघदूतम् इति ग्रन्थस्य रचयिता अस्ति कालिदासः। रघुवंशं कुमारसम्भवम् इति महाकाव्यद्वयम्, मेघदूतम् ऋतुसंहारः इति खण्डकाव्यद्वयम्, मालविकाग्निमित्रम् अभिज्ञानशाकुन्तलं विक्रमोर्वशीयम् इति नाटकत्रयम्। एते ग्रन्थाः कालिदासेन विरचिताः इति ख्यातिः अस्ति। पश्यामः अग्रिमं प्रश्नं पृच्छामि। सिद्धाः भवन्तु। 17 प्रश्नः। धनाधिपतिः कः? धनाधिपतिः इति प्रसिद्धः कः? युष्माकं समयः आरब्धः। अत्र 4 विकल्पाः आगताः। अ देवेन्द्रः, इ कुबेरः, उ वरुणः, ऋ यमः। 4 विकल्पेषु कः विकल्पः साधु उत्तररूपेण भवति इति पश्यामः। सिद्धाः भवन्तु। समयः अतीतः इति सूचना आगता। पश्यामः अत्र साधु उत्तरम् इ कुबेरः। सः धनाधिपतिः अस्ति कुबेरः। अग्रिमं प्रश्नं दर्शयामि। पश्यन्तु अत्र अग्रिमः 18 प्रश्नः अस्ति। अश्विनी, भरणी इत्यादि नक्षत्राणां संख्या। हिन्दूकालमानपद्धत्या अश्विनी, भरणी इत्यादि नक्षत्राणां संख्या कति नक्षत्राणि सन्ति इति पश्यामः। साधु उत्तरं किं भवति इति। अत्र 4 विकल्पाः सन्ति। अ 12, इ 10, उ 27, ऋ 6। कः विकल्पः साधु उत्तररूपेण भवति इति निरीक्षणं कुर्वन्तु। प्रप्रथमम् उत्तरं लिखन्तु। समयः अतीतः अस्ति। पश्यामः किं भवति साधु उत्तरं। 27 उ इति विकल्पः साधु उत्तरम् इति दर्शयति। अत्र उ 27 नक्षत्राणां संख्या भवति। अग्रिमं प्रश्नं दर्शयामि। सिद्धाः भवन्तु। 19 प्रश्नः। अत्र आगतः अस्ति वसिष्ठमहर्षेः पत्नी का? वसिष्ठमहर्षेः पत्नी। 4 विकल्पाः सन्ति अत्र। अ अरुन्धती, इ अनसूया, उ मैत्रेयी, ऋ वारुणी। वसिष्ठमहर्षेः पत्नी। बहवः जानन्ति उत्तरम्। उत्तरं लिखित्वा सिद्धाः भवन्तु।
समयः अतीतः अस्ति युष्माकम्। इदानीं पश्यामः किमस्ति साधु उत्तरम् इति। अत्र वसिष्ठमहर्षेः पत्नी भवति अरुन्धती इति साधु उत्तरम्। अन्तिमः प्रश्नः भवति इदानीं। सर्वे सिद्धाः भवन्तु। अस्तु, 20तमः प्रश्नः आगतः। रावणस्य अम्बायाः नाम किम्? युष्माकं समयः आरब्धः अस्ति। पश्यामः चतुरः विकल्पान्। अ कैकेयी, इ कैकसा, उ मन्दोदरी, ऋ शान्ता। रावणस्य मातुः अथवा अम्बायाः जनन्याः नाम किम्? साधूत्तरं सम्यक् चिन्तयित्वा लिखन्तु। उत्तरं सिद्धम् इति भावयामि। अस्तु, समीचीनम् उत्तरं किमस्ति इति पश्यामः। इ कैकसा इति साधूत्तरमस्ति। रावणस्य मातुः नाम कैकसा इति। अस्तु, एवं 20 प्रश्नाः अत्र आसन्। भवन्तः 20 प्रश्नानाम् उत्तराणि लिखितवन्तः। कति उत्तराणि साधु उत्तराणि आसन्, भवन्तः कति अङ्कान् प्राप्तवन्तः इति अत्र प्रतिस्पन्दविभागे लिखन्तु। शुभमस्तु। सदापि अस्माकं वैदिकपरम्परायाः अनुवर्तनं कुर्वन्तु, रक्षणं कुर्वन्तु।